दशकं 99। विष्णोर्वीर्याणि को वा कथयतु धरणेः कश्चरेणुन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायां तद्भक्ता यत्र माद्यन्ति अमृतरस मरन्दस्य यत्र प्रवाहः आद्याया शेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवेय प्रतिशते हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्मयो वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतः पूर्णो यशोभिः त्वरितमभिसरेत् प्राप्यमन्ते पदं ते हे स्तोतारः कवीन्द्राः तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपातलीलाकथाभिः जानन्तश्चास्य नामानि अखिलसुखकराणीति सङ्कीर्तयध्वं हे विष्णु कीर्तनाद्यैः तव खलु महतः तत्त्वबोधं भजेयम् विष्णो कर्माणि सम्पश्यत मनसि सदा यै स धर्मानबध्नाद् यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतः त्वन्महिम्नोऽवसानं देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविधनुतिवचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र त्वय्येव जीवाः जलशयनहरे सङ्गता ऐक्यमापन् तस्याजस्य प्रबोधे विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत् कर्णिकं लोकरूपं हे लोकाः विष्णुरेतद्भुवनमजनयत्तन्न जानीत यूयं युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं निहारप्रख्यमाया परिवृतमनसः मोहिता नामरूपैः प्राणप्रीत्यैकतृप्ताः चरतमकपराः हन्तने चामुकुन्दे मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिषु आविष्टो हृद्गतत्वाद् अमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतो नन्दशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भाग एवाखिल भुवनतया दृश्यते त्रिंशकल्पं भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते गुरुवायूरप्पा शरणम् अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णरोगात् गुरुवायूरप्पा शरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।